ी पूर्णबोधगुरुतीर्थपयोधि पारा कामारिमाक्षविषमाक्ष शिरः स्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना जीवेश भेदगुणपूर्तिजगत्सु सत्त्वनीचोच्च भावमुखनक्रगणैः समेता दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्रवाग्देवता सरिदमु विमलीकरोतु श्रीराघवेन्द्रः सकलप्रदाता स्वपादकम् जध्वज भक्तिपद्भ्यः अघाद्रिसम्भेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽ भवतु माम् सदाजम् श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्ध समस्त सम्पत् देवस्वभावो सततम् स भूजात् भव्यस्वरूपो भव दुःखतूल सुखधैर्यशाली समस्तदुष्टग्रह निग्रहेशो निरस्तदोषो निरपद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाटवादीन् दत्त्वा शरीरोत्थसमस्तदोषान्हत्वा सनो व्याद्गुरुराघवेन्द्रः सुरनदी मुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुस्तापत्रगदाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धितोऽग्रहमहापापहस्तंस्रगे यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायित यत्पादपद्मपरिकीर्तनजीर्णवाचस्तद्दर्शनम् दुरितगाननगावभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमद्भवदवर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराड् गुरुर्भे ज्ञानभक्तिसुपुत्रायुर्यश श्रीपुण्यवर्धनः प्रतिवादिजस्वान्तभेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतश्रीषः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दजादाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्तिसंशजापस्मृतिक्षजाः तन्द्राकम्पवचष्टौक्षमुखा ये चेन्द्रियोद्भवाः दोषास्तेनाशमायान्ति राघवेन्द्रप्रसादतः ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताग्भावितान्नित्यविष्टार्थास्युर्नसंशयः हन्तु नष्टकायजाम् दोषादात्मात्मीयसमुद्भवानि सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवि ते इति कालत्र नित्यम् प्रार्थनाम् करोति सः इहामुत्राप्त सर्वेष्टो मोदते नात्र संशयः अगम्यमहिमालोके राघवेन्द्रो महायशाः श्रीमध्वमदुग्धाब्धिचन्द्रोवतु सदानघः सर्वयात्राफलावाप्त्यै यथाशक्तिप्रदक्षिणम् करोमि तव सिद्धस्य वृन्दावनगतम् जलम् शिरसाधारजाम्यद्य सर्वतीर्थफलात्तरे सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थज्ञानसिद्धजे संसारे क्षयसागरे प्रकृतितो गाधे सदा दुस्तरे सर्वावद्यजलग्रहैरनुपमैः कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे वितभयस्तोमादिफेनोत्कटे दुःखोत्कृष्टविशेषमुद्धरगुरो मामग्नरूपम् सदा राघवेन्द्रगुरुस्तोत्रम् यः पठेद्भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरजा भवेत् अन्धोऽपि दिव्यदृष्टिः वाक्पतिः पूर्णाजुः पूर्णसम्पत्तिस्तोत्रस्यास्य जपाद् भवेत् यः पिबेज्जलभेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात् यद्बृन्